अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। सर्वादौ प्रमुखाः वार्ताः। अद्य महाराष्ट्रं देशस्य बृहत्तम जलपोताश्रयस्थलपरियोजनायाः उपहारं प्राप्स्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना आधारशिला स्थापयिष्यते। आर्थिकगतिविधिभिः साकम् अत्र अन्ताराष्ट्रियव्यापारनिमित्तं नूतनद्वाराणि उद्घाटयिष्यन्ते। प्रधानमंत्री नरेंद्र मोदी अद्य मुंबई ग्लोबल फिनटेक फेस्ट 2024 इत्येतस्य विशेषसत्रं संबोधयिष्यति। भारतस्य अन्येषां विविधदेशानां च नीतिनिर्मातारः, वरिष्ठ अधिकोषपतयः, शिक्षाविदाः, वरिष्ठौद्योगिकाश्च भागं संग्रहीष्यति। झारखण्डस्य पूर्वमुख्यमन्त्री चम्पाई सोरेन इत्येषः अद्य नूतनराजनैतिकयात्रारम्भं कुर्यात्। रांची इत्यत्र आयोजिते कार्यक्रमे भाजपेति दले प्रविष्टः स्यात्। अनारतं जायमानेन वृष्टिकारणेन गुजरात राज्यस्य अनेकेषु भागेषु जलोगस्थितिः गम्भीरा। मुख्यमंत्री भूपेन्द्र पटेलः गांधीनगरे राज्यापत्कालीन परिचालनकेन्द्रं निरीक्षितवान्। अधिकारिणः सजवं कार्यार्थं तेन प्रदत्तः निर्देशः। पेरिस और पैरालंपिक इति प्रतियोगितायां अद्य पैरा बैडमिंटन, पैरा शूटिंग, पैरा तीरंदाजी इति प्रतियोगितात्रये भारतीयक्रीडकाः स्वीयां प्रतिभां प्रदर्शयिष्यन्ति। 10 मीटर एयर राइफल क्वालिफिकेशन इति स्पर्धायाम् अवनीलेखारायाः प्रदर्शने समेषां दृष्टिः। अथ वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी अद्य महाराष्ट्रस्य पालघर जनपदे दहानुं निकषा वधावने भारतस्य विशालतमायाः जलपोताश्रयस्थलपरियोजनायाः शिलान्यासं कुर्यात्। एतस्य जलपोताश्रयस्थलस्य निर्माणं वधावन पोर्ट प्रोजेक्ट लिमिटेड इत्यनेन करिष्यते। एतत् हि जवाहरलाल नेहरू पोर्ट अथॉरिटी अथ च महाराष्ट्र मैरीटाइम बोर्ड MMB इत्यनयोः निर्मितम् एकं विशेषप्रयोजनपरं वाहनमस्ति। अस्याः परियोजनायाः व्ययः 670,000,000,000 सन्ति। एतस्मिन् सार्वजनिक-निजी सहभागिता विधाने प्रमुख अन्तर्गतं संरचनानां टर्मिनल इत्यादीनां वाणिज्यिक अन्तर्निर्मितं संरचनानां विकासः अपि अन्तर्भवति। महाराष्ट्र पालघर मण्डलस्य वाधवन नगरे सर्वऋतोः हरितक्षेत्रस्य गहनस्य प्रमुखस्य जलपोताश्रयस्थलस्य रूपेण वधावन जलपोताश्रयस्थलस्य विकासः भविष्यति। प्रधानमंत्री नरेंद्र मोदी मुंबई नगरे अद्य ऐषमः ग्लोबल फिनटेक फेस्ट इत्यस्य विशेषसत्रं संबोधयेत्। JRF इत्यस्य आयोजनं पेमेंट्स काउंसिल ऑफ इंडिया, नेशनल पेमेंट्स कॉर्पोरेशन ऑफ इंडिया, फिनटेक कंजर्वेंस काउंसिल इत्येताभिः परिषद्भिः संयुक्तरूपेण क्रियते। भारतस्य विभिन्नदेशानां च नीतिनिर्मातारः, नियामकाः, वरिष्ठवित्तकोषाधिकारिणः, उद्योगजगतः दिग्गजाः, शिक्षाविदः इत्येतान् समेत्य प्रायः 800 वक्तारः सम्मेलने 350 अधिकानि सत्राणि सम्बोधयिष्यन्ति। अत्र फिनटेक इति परिदृश्यस्य नवीनतम नवाचारानपि प्रदर्शिताः भविष्यन्ति। हरियाणा विधानसभा निर्वाचनमालक्ष्य राजनैतिकदलानां गतिविधयः तीव्रीभूताः। दलस्य प्रत्याशिनां नामनिर्णयार्थं भाजपेति दलस्य केन्द्रीयनिर्वाचनसमितेः उपवेशनं गतदिवसे समाचरितं गतम्। दिल्लीस्थिते भाजपेति दलस्य मुख्यालये समायोजिते एतस्मिन् उपवेशने प्रधानमंत्री नरेंद्र मोदी, दलस्य राष्ट्रीय अध्यक्षः JP नड्डा अथ दलस्य वरिष्ठनेतारः सम्मिलिताः अभवन्। अनुमीयते यत् केन्द्रीयनिर्वाचनसमितेः उपवेशनानन्तरं प्रायः सकलानपि 90 विधानसभासनानां कृते प्रत्याशिनां नामघोषणा भविष्यति इति। झारखण्ड राज्यस्य पूर्वमुख्यमन्त्री चम्पाई सोरेनः इत्येषः
जीवनस्य नवाध्यायं प्रारभते। सः अद्य भाजपेति दलं प्रविशति। तदीयः एषः पदक्रमः झामुमो इति स्थलाय आघातत्वेन अस्ति। तत्रैव भाजपेति दले तदीय समावेशनेन कोल्हान स्थले भाजपेति दलम् इतोपि सुदृढं भविष्यति। सः स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् निजपदत्यागकारणानि मया संविभाजितानि। तेन एतदपि कथितं यत् हेमन्त सोरेन इत्येतस्य नेतृत्वयुतं दलं परित्यक्तुं बाधितः आसम्, यतोहि तद्दलं लक्ष्याच्युतं गतमासीत्। चम्पाई सोरेन इत्येषः कथितवान् यत् झामुमो वासिनः तस्य कृते परिवारत्वेन सन्ति, अथ सः झारखण्डस्य आदिवासी दलित वञ्चितवर्गाणां सामान्यजनतायाः च हितं निध्याय सदैव संघर्षं समाचरिष्यति। भारतीय विदेश सेवायाः प्रशिक्षणाधिकारिणः गुरुवासरे प्रधानमन्त्रिणा नरेन्द्रमोदिना सह संवादं कृतवन्तः। एतस्मिन् समूहे 15 विभिन्नेभ्यः राज्येभ्यः केन्द्रशासितप्रदेशेभ्यः च 36 भारतीय विदेश सेवाधिकारिणः प्रशिक्षणं प्राप्नुवन्ति। प्रधानमन्त्री मोदी उक्तवान् यत् अद्यतनं भारतं परस्परं सम्मानेन गौरवेण च विश्वेन सह संवादं करोति। प्रशिक्षणाधिकारिणः प्रधानमन्त्रिणः नेतृत्वे विदेशनीतेः सफलतायाः प्रशंसाम् अकुर्वन्। तस्य आगामी दायित्वसम्बद्धेषु कार्येषु प्रशिक्षणाधिकारिणः परामर्शान् याचितवन्तः। प्रधानमन्त्रिणा परामर्शः प्रदत्तः यत् ते यत्र यत्र पदस्थापिताः भवन्ति तत्र तत्र देशस्य संस्कृतिं गौरवं च निध्याय तत्र प्रदर्शयितुं प्रयासं कुर्वन्तु इति। जम्मूकश्मीरस्य कुपवाड़ा जनपदे सुरक्षाबलैः महती सफलता प्राप्ता। LOC इति नियन्त्रणरेखायां पृथक् पृथक् आचरिते अन्वेषणाभियाने सुरक्षाबलैः 3 आतङ्कवादिनः व्यापादिताः। एतदनु माचिलक्षेत्रे आतङ्किद्वयमथ तङ्गधारक्षेत्रे एकः आतङ्कवादी सुरक्षाबलैः व्यापादितः। भारत बांग्लादेश सीम्नि 4 बांग्लादेशीयाः नागरिकाः सिलिगुडी क्षेत्रान्तर्गतं सीमसुरक्षाबलेन निगडिताः। एते बांग्लादेशीयाः ढोलापारा ग्रामात् निगडिताः। अन्वेषणकाले तेभ्यः 4 दूरवाण्यः बांग्लादेशस्य मुद्राः च गृहीताः। सीमसुरक्षाबलेन उक्तं यत् वयम् उत्तरबङ्गसीम्नि राष्ट्रविरोधी तत्त्वानां कुत्सितपरिकल्पनाः विफलीकर्तुं सीमायाः अखण्डतां च स्थापयितुं प्रतिबद्धाः स्मः। गुजरात राज्ये जायमानेन वृष्ट्याधिक्येन जलौघेन च जनजीवनं महत् दुष्प्रभावितं जातं। सहस्रशः जनाः तत्र सुरक्षितस्थानेषु प्राप्यन्ते। अत्रान्तरे गुजरात राज्यस्य मुख्यमन्त्री भूपेन्द्र पटेलः अथ राज्यस्य गृहमन्त्री हर्ष संघवी इत्येषः वडोदरास्थलं प्राप्य प्राशासनिकविद्यालयेषु शरणं प्राप्तवन्तः प्रभाविजनान् मिलितवन्तौ। नेतृद्वयेन स्थितिं समीक्षितुम् अधिकारिभिः समं तत्र उपवेशनमपि समाचरितम्। अत्रान्तरे गुजरात राज्यस्य गृहमन्त्री हर्षः सांघवी इत्येषः उक्तवान् यत् क्षतेः सर्वेक्षणं समाचर्यमाणमस्ति, येन जनाः यथाशीघ्रं सहायतां प्राप्नुवन्तु इति। भाई पटेल जी ने वडोदरा शहरीजनों से मिले, निरीक्षण किया एवं कलेक्टर ऑफिस में सभी चुने हुए प्रतिनिधि एवं एडमिनिस्ट्रेटिव डिपार्टमेंट के साथ बैठक करके कई महत्वपूर्ण निर्णय और कई महत्वपूर्ण सूचना उन्होंने दी है। जो नुकसानी हुई है उसका सर्वे और सर्वे के साथ वो रिपोर्ट जल्द से जल्द सरकार में रजू किया जाए, जिसके आधार पर सरकार पैकेज नक्की कर पाए। ये सभी व्यवस्थाएं राज्य सरकार द्वारा मुख्यमंत्री जी के निर्देश से काम चालू किया गया। तावत् गुजरात राज्ये जायमानेन वृष्टाधिक्येन राज्यस्य अनेकेषु भागेषु जलौघस्थितिः समुत्पन्ना। ऋतुविभागेन आगामिने 24 होरावधौ सौराष्ट्र कच्छ दक्षिण गुजरातस्य अनेकेषु भागेषु अनारतं वृष्टेः अनुमानम् अभिव्यक्तमस्ति। अत्रान्तरे राज्यस्य मुख्यमन्त्री भूपेन्द्र पटेलः वडोदरास्थले गान्धीनगर राज्यापत्कालीने परिचालनकेन्द्रं प्राप्तवान्। सः जनपदाधिकारिणा समं दृश्यश्रव्यतन्त्रमाध्यमेन प्राकृतिकापदातः साहाय्यं प्रापयितुं समीक्षामन्त्रणां कृतवान्। अत्र उपवेशने मुख्यसचिवः राजकुमारः अथ वरिष्ठसचिवः अपि उपस्थितौ आस्ताम्।
जगद्गुरु रामानंदाचार्य राजस्थान संस्कृत विश्वविद्यालये गतदिवसे अर्थात् बृहस्पतिवासरे संस्कृत सेवा सम्मान समारोहः समायोजितः गतः। अत्रान्तरे संस्कृतक्षेत्रे कृतं योगदानमवलम्ब्य अनेके प्राचार्याः वरिष्ठाध्यापकश्च संस्कृतसेवासम्मानेन सम्मानितं गताः। एतस्मिन् विश्वविद्यालये उत्कृष्टकार्यार्थम् अनेकेभ्यः संस्कृताचार्येभ्यः प्रशस्तिपत्राणि अपि प्रदत्तं गतानि। सम्मानसमारोहं सम्बोधयन् छबड़ा विधायकः अथ पूर्वमन्त्री प्रतापसिंहः सिंघवी इत्येषः उक्तवान् यत् संस्कृतभाषा सर्वाधिकी वैज्ञानिकी अथ व्यावहारिकी अस्ति। अनेन संस्कृतभाषामाध्यमेन सर्वाः भारतीयभाषाः शब्दभावसाहित्यं च प्राप्नुवन्ति। अतः समाजेन प्रशासनेन च सम्मिल्य संस्कृतभाषायाः संस्कृतसाहित्यस्य च संवर्धनार्थं प्रयासः कर्तव्यः। विश्वविद्यालये नवपाठ्यक्रमाणां समारम्भः भवितव्यः। आयुर्वेद वास्तु संगीत प्राकृतिकचिकित्सादि विषयैः सममेव जैनदर्शनमधिकृत्य विश्वविद्यालये कार्यम् आवश्यकमस्ति, येन सामान्यजनता विश्वविद्यालयेन संयुक्ता स्यात्। सः एतदपि उक्तवान् यत् संस्कृते निहितानां रहस्यानाम् अनुवादं समाचर्य जनान् यावत् संस्कृतज्ञानं प्राप्नुयात् इत्येतस्य उत्तरदायित्वं संस्कृतविदुषामस्ति। समारोहस्य अध्यक्षतां कुर्वन् विश्वविद्यालयस्य कुलपतिः प्रोफेसर रामसेवक दुबे इत्येषः संस्कृतभाषायाः प्रसारम् उद्दिश्य विश्वविद्यालयद्वारा विधीयमानानां गतिविधीनां विषये अपि विज्ञापितवान्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।